चतुष्षष्ट्या तंत्रैः सकलमति संधाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसव परतंत्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिल पुरुषार्थैकघटना स्वतंत्रं ते तंत्रं क्षितितलमवातीतरदिदम्। शक्तिः कामः क्षितिरथरविः शीतकिरणः स्मरो हंसः शक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम्। स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्तः सुरविघृतधाराहुतिशतैः। शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम्। अतः शेषः शेषीत्ययमुभय साधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परम्। त्वमेव स्वात्मा परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभ्रुषे। तवा
चक्रस्थम् तपनशशिकोटिद्युतिधरम् परम शंभुं वंदे परिमिलित पार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि भालोक भुवने। विशुद्धो ते शुद्ध स्फटिक विशदं व्योमजनकं शिवं सेवे देवीं अपि शिवसमान व्यवसितां ययोः कांत्या यांत्या शशिकिरण सारूप्य सरणे विधूतांतर्ध्वान्ता विलसति चकोरीव जगति। समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजे हंसद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणति यदा दत्ते दोषात् गुणमखिलमप्यः पय इव। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरण परिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। तवाधारे मूले सहसमयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्याम् जज्ञे
जनक जननी मत जगदिदम्।